ओम अथ चतुर्थस्कन्धे एकादशोऽध्यायः। मैत्रेय उवाच निशम्य गददामेवं ऋषीणां धनुषिध्रुवः सन्तते अस्त्रमुपस्पृश्य यन्नारायणनिर्मितं सन्दीयमाने तस्मिन् माया गुह्यकनिर्मिताः क्षिप्रं विनेशुर्विदुर क्लेशाज्ञानोदधे यथा तस्या शास्त्रं धनुषि प्रयुञ्जतः स्वर्णपुङ्गाः कलहंसवाससः विनिसृता आविविशुर्द्विषद्बलं यथा वनं भीमरवाशिकण्ठिनः तैस्तिग्मधारैः प्रदने शिलीमुखैः इतस्ततः पुण्यजना उपधृताः तमप्यधावन् कुपिता उदायिताः सुपर्णमुन्नत्तपनायिवाहयः सतान् प्रषद्गैरभिधावतो मृदे निकृतबाहोरुशिरोधरोधरान् निनाय लोकं परमर्कमण्डलं व्रजन्ति निर्भिद्य मूर्ध्वरेतसः तान् हन्यमानान् अभिवेक्ष्य गुह्यगान् अनागसश्चित्ररथेन भूरिशः औतानपाद्भिं कृपया पितामहो मनुर्जघादोपगतः स शिभिः मनुरुवाच अलं वत्सादिरोषेण तमोद्वारेण पाप्मना येन पुण्यजनान्येतान् अवधीस्त्वमनागसः नास्मत्कुलोचितं तात कर्म इतत्सद्विगर्हितं वदो यदुपदेवाना आरब्धस्ते अकृतैनसां नन्वेगस्यापराधेन प्रसङ्गात् बहवो हताः भ्रातुर्वधाभिदप्तेन त्वयाङ्गभ्रातृवत्सल नायं मार्गो हि साधूनां ऋषिकेशानुवर्तिनां यदात्मानं परागृह्य पशुवद्भूतवैशसम् सर्वभूतात्मभावेन भूतावासं हरिं भवान् आराध्यापदुराराध्यं विष्णोस्तत्परमं पदं सत्वं हरेरनुध्यातः तत्पुंसामपि सम्मतः कथं त्ववध्यं कृतवान् अनुशिष्यन् सतां व्रतं विदीक्षया करुणया मैत्र्या च किल जन्तुषो समत्वेन च सर्वात्मा भगवान् सम्प्रसीदति सम्प्रसन्ने भगवते पुरुषः प्राकृतैर्गुणैः विमुक्तो जीवनिर्मुक्तो ब्रह्मनिर्वाणमृच्छति बोधैः पञ्चविरारब्धैर्योषित् पुरुष एव हि तयोर्व्यवायात् सम्बोधिः योषित् पुरुषयोरिह एवं प्रवर्तते सर्गः सिद्धिः संयम एव च गुणव्यधिघरात् राजन् मायया परमात्मनः निमित्तमात्रं तत्रासीत् निर्गुणः पुरुषशबः व्यक्ताव्यक्तमिदं विश्वं यत्र भ्रमति लोहवत् सकल्विदं भगवान् कालशक्त्या गुणप्रवाहेन विभक्तवीर्यः करोत्य कर्तैव निहन्त्य हन्ता चेष्टा विभुम्नः खलु दुर्विभाव्या सोऽनन्दो अन्धकरः कालो अनादिरादिकृतव्ययः जनं जनेन जनयन् मारयन् मृत्युनान्तकं न वै स्वपक्षोऽस्य विपक्ष एव वा परस्य मृत्योर्विशदः समं प्रजाः तं धावमानम् अनुधावन्त्यनीशा यदा रजांस्य निलम्बूतसङ्गाः आयुषोपचयं जन्तोः तदैवोपचयं विभोः उभाभ्यां रहितः स्वस्थो दुस्तस्य विददात्यसौ केचित् कर्म वदन्त्येनं स्वभावम् अपरे नृप एके कालं परे दैवं पुंसः कामम् परे अव्यक्तस्य अप्रमेयस्य नानाशक्त्युदस्य च न वै चिकीर्षितं तात को वेदात् स्वसम्भवं न चैदे पुत्रगभ्रातुः हन्तारो धनदानुगाः विसर्गाधानयोस्तात पुंसो दैवं हि कारणं स एव विश्वं सृजति स एवावधिहन्ति च अतापि अनङ्गारात् अनाजदे गुणकर्मभिः एष भूतानि भूतात्मा भूदेशो भूतभावनः स्वशक्त्या मायया युक्तः सृजत्यदि च भापादि च तमेव मृत्युममृतं ताददैवं सर्वात्मनो बेहि जगत्परायणं यस्मै बलिं विश्वसृजो हरन्ति गावो यथा वै नसिधामयन्त्रिताः
यपञ्चवर्षो जननीं त्वं विहाय मातुः सपत्न्या वचसा भिन्नमर्मा वनं गदस्तपसा प्रत्यकक्ष कक्षमाराध्यलेभे मूर्निपदं रतिर्लोक्याः तमेन मङ्गात्मनि मुक्तविग्रहे व्यपाशिदं निर्गुणमेकमक्षरम् आत्मानमन्विच्चं विमुक्तमात्मदृक् यस्मिन्निदं वेदमसत्प्रदीयते त्वं प्रत्यगात्मनि तदा भगवत्यनन्त आनंदमात्र उपपन्न समस्त शक्तौ भक्तिं विदाय परमां शनकैरविद्या ग्रन्थिं विभेत्स्यसि ममाहमिति प्ररूढं सम्यच्चरोषं भद्रं ते प्रदीपं श्रेयसां परं श्रुतेन भूयसा राजन् अगदेन यदामयं येनोपसृष्टात् पुरुषात् लोक उद्विजते वृषं न बुधस्तत्वशं गच्छेत् इच्छन्न भयमात्मनः हेलनं गिरिशभ्रादोर्धनदस्य त्वया कृतं यज्जग्निवान् पुण्यजनान् भ्रातृघ्निना नित्यमर्षितः तं प्रसादाय वत्सासो सन्नद्या प्रश्रयोक्तिभिः न यावन्महदां तेजः कुलं नो अभिभविष्यति एवं स्वयंभुवः पौत्रम् अनुशास्य मनोर्ध्रुवं तेनाभिवन्दितः साकं ऋषिभिः स्वपुरं ययो श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरु महाराज की जय।